परब्रह्मणे नमः। श्रीगुरुभ्यो नमः। श्रीमद्भगवद्गीता अतः षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रिता कर्मफलं कार्यं कर्म करोति यः ससंन्यासी च योगी च निर्नचाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। लयसंयस्तसंकल्पो योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव क्षमाकारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मफलमुच्यते सर्वसंकल्पसंन्यासी योगारूढस्य तोच्यते। उद्धरेवात्मनात्मानम् आत्मानं प्रसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मनस्तस्य येनात्मैवात्मना जितः। हरि ओम तत्सत्।